कुजो भौमो भूतितो भूमिनन्दनः अंगारकूयमश्चैव सर्वरोगापहारकः वृष्टिः कर्ता पहर्ता च सर्वकामा फलप्रदः। एतानि कुजनामानि नित्यानि श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। स्तोत्रं मङ्गलकस्य एतत् पठनीयं सदा नम्भि न तेषां भौमजापीव स्वल्पापि भवति क्वचित्। ॐ ओङ्कारकाय नमः। रणं नश्यतु मे प्रभो। ॐ भौमाय नमः। धनं वर्धतु मे सदा। नश्यन्तु मां सर्वदा अतीव क्रतुरारा भोगमुक्तजितात्मनाः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तच्चन।